from Hyderabad. Yes, sir. You are requested to present your paper. Thank you. कस्तूरी तिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे वरमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठे च मुक्तावली गोपस्त्री परिवेष्टितो विजयते गोपालचूडामणिः। हरि ओम नमस्कारः शुभ सायंत्रम्। अद्य अस्माकं छात्रसञ्चालकः अपि एतत् महद् अवकाशं दत्तवतेभ्यः एतत् विश्वविद्यालयस्य आचार्याः उपेन्द्रराव महोदयानां वंदनं समर्प्य अहम इदानीं मम पत्रमस्ति रामानुज विरचिता गीता भाष्य प्रोक्ता भक्तिधारा। अत्र भगवद्गीता अस्ति। भगवद्गीतां तु सर्वे जानन्ति एव। वेदव्यासः भीष्मपर्वे प्रस्तुतीकृतं। तद् भगवद्गीतस्य अवगहनं कृते रामानुजाचार्येण भगवता रामानुजेन गीताभाष्यसूत्रेण कथा दीयतामिति एतत् भक्तिधारस्य विषये मम पत्रमस्ति। इदानीम् अत्र एतत् पत्रं कृते मम परिशोधने रामायणतः कति विषयानि उपनिषत्तः अपि स्वीकृतं, भागवतपुराणतः संस्कृतसाहित्यचरित्रमपि स्वीकृत्य लिखितमेतत्। ओम पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्बा त्वम् अनुसन्दधामि भगवद्गीते भवद्वेषिणीम्। अवतारिका मम पत्रम् अत्र धर्मार्थकाममोक्षाणां चतुर्विधपुरुषार्थानां साधनं मानवस्य लक्ष्यं भवति। यदा धर्मार्थकाममोक्षेषु वैचक्षण्यं कलासु च प्रीतिं करोति कीर्तिं च साधुकाव्यं तदेव अत्र वेदव्यासकृत एतत् भगवद्गीतायामपि धर्मार्थकाममोक्षां मोक्षस्य साधने तेषु पुरुषार्थेषु मोक्ष एव प्रधानो भवति। कठोपनिषदि अपि अर्थकामौ नचिकेताः न इच्छति स ब्रह्मविद्यामेव उपदिशतु इति यमधर्मराजं प्रार्थना करोति। अत्र मोक्षस्य प्राधान्यता प्रोक्ता। समस्तमपि वैदिकसाहित्यं मोक्षमार्गोपदेशेन विना नैव विश्राम्यति। उपनिषदः ब्रह्मसूत्राणि भगवद्गीता चेति प्रस्थानत्रयं मोक्षविषये चरमप्रमाणत्वेन विराजते। भगवद्गीता प्रस्थानत्रये अन्यतमा भगवद्गीता महाभारत अंतर्गत महाभारतस्य प्रणेता वेदव्यासः साक्षात् महाविष्णुरेव प्राशस्त्यम् उद्देश्य अधो निर्दिष्टं श्लोकं यदमस्ति सर्वे जानन्त्येव। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। भगवद्गीतायाः प्राशस्त्यं सर्वं विदितमेव। तस्याः वैशिष्ट्यम् अधो निर्दिष्टं श्लोको व्यनक्ति। सर्वोपनिषदो गावो दोग्धो गोपालनन्दनः पार्थो वत्सः सुधीर्भोक्ता। सर्वोपनिषदो गावो दोग्ध गोपालनन्दनः पार्थो वत्सः सुधीर्भोक्ता दुग्धं गीतामृतं महत्। एतदपि जानन्त्येव। इदानीं
रामानुजाचार्यमुद्दिश्य विशिष्टाद्वैतस्य प्रथमो व्याख्याता प्रवर्तक श्रीरामानुजाचार्य आसीत्। स हि विक्रम अनन्तरं 94 तमे वर्षे जातः इति केचित्, अपरे तं तत्पूर्ववर्तिनमपि मन्यन्ते। द्रविडमण्डले भूस्तपुरी वास्तव्यस्य केशवभट्टस्य भार्यायां मात्सर्याख्यां जातो असौ मातुलात् यादवप्रकाशाख्यात् लब्धविद्याः अद्वैत विमुखा मतिः स्वयमेव विशिष्टाद्वैतमतं प्रावर्तयत्। तेन च श्रीभाष्य ब्रह्मसूत्रभाष्यं विरचितं। तस्य च वेदान्तदीप वेदान्तसारः वेदान्तदीपः वेदार्थसारः गद्यत्रय गीताभाष्य आदि ग्रन्थश्च प्रसिद्धाः। अनेन विरचितानि शरणागत वैकुण्ठ श्रीरंग गद्यानि भक्तिभावपूर्णानि भवन्ति। विशिष्टाद्वैत सिद्धान्तः इदानीम् ईश्वरस्य चित् अचित् विशिष्टत्वे विश्वस्तमिदं मतं भोक्तृभोग्य नियामकत्वेन व्यवस्थितान् त्रिविधान् पदार्थान् मन्यन्ते। तत्र चितो जीवाः अचित् दृश्यं जगत् चेति कथ्यन्ते। चित्संज्ञकाः जीवाः परमात्मनः सकाशात् भिन्नाः नित्याः अनुपरिणामाश्च। अचित् शब्दवाच्यं दृश्यं जडं जगत् त्रिविधं भोग्य भोगोपकारण भोग्यायतन भेदात्। तस्य कर्ता उपादानं च ईश्वरः पुरुषोत्तमो वासुदेव आदि पदवेदनीयाः। स च परमकारुणिकः भक्तवत्सलः स्व उपासक अनुगत। ईश्वरस्य चित् अचित् विशिष्टत्वेन विश्वस्तमिदं मतं भोक्तृभोग्य नियामकत्वेन व्यवस्थितान् त्रिविधान् पदार्थान् मन्यते। तत्र चितो जीवाः अचित् दृश्यं जगत् चेति कथ्यन्ते। चित्संज्ञकाः जीवाः परमात्मनः सकाशात् भिन्नाः नित्याः अनुपरिणामाश्च। अचित् शब्दवाच्यं दृश्यं जडं जगत् त्रिविधं भोग्य भोगोपकारण भोगायतन भेदात्। तस्य कर्ता उपादानं च ईश्वरः पुरुषोत्तमो वासुदेव आदि उपवेदनीयाः। स च परमकारुणिकः भक्तवत्सलः स उपासक अनुगत उपासना अनुगुण तत् फलदाता प्रदानाय स्वलीलावशात् आर्चविभाव व्यूहः सूक्ष्मान्तर्यामिद भेदेन पंचदा अवशिष्यते। भक्तिः भक्तिमुद्दिश्य तत्रापि निरतिशय भक्तिमुद्दिश्य अत्र ओके निरतिशयानन्दप्रिया अनन्य प्रयोजनक सकलेतर वैतुष्यवान् ज्ञान विशेष एव भक्तिः। अत्र भक्तिमुद्दिश्य निरातिशय अपितु निरातिशय आनंदप्रिया अनन्य प्रयोजनक सकलेतर न इतर सकलेतर वैतृष्यवान् ज्ञान विशेष एव भक्तिः इति भक्तिमुद्दिश्य दत्तवन्तः। मोक्ष साधन सामग्र्यायां भक्तिरेव गरीयसी इति आर्योक्तिः। भगवद्गीतायां श्रीकृष्णो अनन्य भक्तिं प्राकटयत्। अनन्य चिंतायन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् इति एतत् 9 अध्याये 22 श्लोकमस्ति। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज
अहं त्वां सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः। एतदपि 16 अध्याये 660 श्लोकमस्ति। भक्तिरपि रसत्वेन परिगणितः रूपकगोस्वामिनः। भक्तिरस अमृत सिन्धुरिति ग्रन्थे रूपगोस्वामी भक्तिरसं प्रापञ्चिकं कृतवान्। अस्तु, भक्तिरसस्य प्रस्तुतिः अखिल जगन्मंगल प्रासंगस्य अग्नेनापि मायस्य क्रियते सुहृदां प्रमोदाय अनन्याभिलाषी शून्यम्। अस्तु, एतत् रूपगोस्वामी भक्तिरसः पंचधा भवति इति उवाच। मुख्यो भक्तिरसः पंचविधः शान्तादिरिति दीयते। अत्र श्रीरामानुज विरचित गीता भाष्य प्रोक्ता भक्तिधारा। इदानीं गीताभाष्ये रामानुजाचार्यः भक्तिं सम्यक् विशदयत्। भक्ताः द्विविधाः इति तस्य मतं। तौ भक्तौ केचन भक्ताः श्रीकृष्णं देवा सकल विभूतियुक्तम् अनवधिक अतिशय सौंदर्य सौशील्य सार्वज्ञः सत्यसंकल्पादि अनंतगुण सागरं परिपूर्णम् उपासते। अपि द्वितीयः केचन भक्ताः देवं प्रत्यगात्मस्वरूपं तदेव च इन्द्रियाणाम् अगोचरम् उपासते। एतत् द्विविधं भक्तिविषयं। भगवन्तं त्वाम् एव परं प्राप्यं मन्वानः। एतत् अस्ति श्लोकं तत्र गीताभाष्यायां। तस्य रामानुजाचार्येण यद् उक्तं पूर्वोक्तद्विविधभक्तयोः कः स्वसाध्यां प्रति शीघ्रगामी भवतीति विषयं रामानुजाचार्यः एवम् अवदत्। अत्यर्थम् अप्रियत्वेन नित्ययोगं काङ्क्षमानः प्राप्य विषयं मनः देवे आवेश्य ये देवम् उपासते ते सुखेन अचिरान् मां प्राप्नुवन्ति इति। अत्यर्थं प्रियत्वेन इति तस्यापि व्याख्यानं भवति चेत् सम्यक् भवति इति। अत्यर्थस्य सर्वदा मनः देवे एव निक्षिप्यते। भागवतपुराणे ध्रुवप्रहलाद आदि भक्तानां चरितैः तद्विषयमेव बोध्यते। सर्वे जानन्ति भागवतपुराणे अपि प्रहलादचरितमस्ति, ध्रुवस्य अस्ति। देवोपासते तानहं मृत्युभूतात् संसारसागरात् अचिरेणैव कालेन समुद्धरिष्यामि इति। एतत् विषयस्य अत्यर्थम् इति प्रियत्वेन एतत् गीतस्य व्याख्यानं दद्मः। ये तु लौकिकानि एतदपि अन्यदस्ति। अतः अतिशयाति पुरुषार्थत्वात् सुलभत्वात् अचिरलभ्यत्वाच्च मयि एव मनः समाधानं कुरु। अहमेव परं प्राप्य इति अध्यवसायं कुरु। अहमेव परमं प्राप्य इति अध्यवसाय पूर्वकामनो निवेशय अनन्तरम् एव मयि निवसिष्यसि इति अर्थः। प्रायो मनुष्याः बाह्यविषयैः आकृष्टाः भवन्ति, मनः देवे निवेशयितुं न शक्नुवन्ति। कठोपनिषत् परां खानि व्यातृणोत् स्वयंभूः तस्मात् परां पश्यति न अनन्तरात्मा। कठोपनिषत् 2 अध्यायः प्रथमवल्ली प्रथमकारिका अस्ति अत्र। अतो गीताभाष्ये रामानुजाचार्यः असमर्थानां मनुष्याणां मार्गान्तरम् उपदिशति। सहसा एव देवे स्थिरं चित्तं समादातुं न शक्नोषिः ततः। अस्तु, अत एव श्रीमद्भागवतपुराणे अपि नवविधभक्तिषु नामकीर्तनमस्ति। नवविधभक्तयः अत्र दीयन्ते। सर्वे जानन्त्येव श्रवणं कीर्तनं स्मरणं
పాదసేవనం అర్చనం వందనం దాస్యం సఖ్యం ఆత్మనివేదనం శ్రవణ కీర్తనం విష్ణోః స్మరణం పాదసేవనం అర్చనం వందనం దాస్యం ప్రఖ్యాత్మ నివేదనం ఇది సఖ్యమాత్మ నివేదనం. కేచన దేవసంబంధి కర్మాణి కర్తుమపి న శక్నువంతి తర్హి తే కథం దేవం ప్రాప్నువంతి ఇది సందేహస్య నివృత్తయే రామానుజాచార్య ఏవం వదతి. మత్ కర్మపరో భవితుం అసమర్థో భవసి చేత్ అక్షరయోగం ఆత్మస్వరూపభావానురూపం పరభక్తి జననం పూర్షట్ కథితం ఆశ్రిత్య తదుపాసతయా సర్వకర్మ ఫల త్యాగం కురు అనేన మయి పరాభక్తి స్వయమేవ ఉత్పద్యతే. ఏతత్ దీయతే. అత్ర సర్వమపి రామానుజాచార్యేణ సామాన్యజనానాం కృతే కథం భగవద్గీతాయాः అవగాహన కథం భవతి ఇతి తత్ క్లిష్టపదానాం అర్థः అత్ర దీయంతే ఇతి మమ పత్రస్య భావమస్తి. అపితు అత్ర ఉపసంహారः ఉపసంహారः ఏవం రామానుజాచార్యः మార్గాంతరానపి ప్రోక్త సులభమార్గేనాపి భక్తో భవితుం ఉపదేశం అదాత్. గీతాభాష్యే రామానుజాచార్య విశ్చితే ఏ విషయాः ప్రోక్తాస్తే విషయాः సామాన్యానపి సులభతయా ఆచరణయోగ్యాः భవంతి. తథా హి సమమైత్రీ కరుణ సమచిత్తాः ఇత్యాదయ విషయానాం వ్యాఖ్యానం సర్వేషాం ప్రయోజనకరం భవతి. గీతా వ్యాఖ్య సర్వాపి ఆధునికకాలే సర్వవిధ జనానాం ప్రాయో మనుష్యాः సర్వకర్మాణాం విషయే సులభ మార్గం ఏవమిచ్చతి. అత్ర రామానుజభాష్యం తాదృశ నరాణాం భక్తాం మార్గం తాదృశ భక్తి మార్గం ప్రాప్తయే అతీవ ప్రయోజనకరం భవతి. ఏన కేనాపి మార్గోపి మనుష్యే భక్తిమేవం ప్రాప్నుయాత్ యతో భక్త్యా ఏవ సహ మోక్షం ప్రాప్నోతి. ఏవం రామానుజాచార్యः గీతాభాష్యే భక్తేః ప్రాధాన్యం తత్ప్రాప్తి మార్గాన్ చ సులభశైల్యాः సుస్పష్టమకరోత్. కో దేవస్య ప్రియः इति वदन् रामानुजाचार्यः शत्रोरपि परोपकारं कुर्यात् शत्रुमपि निद्वेषेत् इति अंशं विशदयत्. अधुना सर्वे जनाः एतदेकमपि अंशम् अनुसरन्ति चेत् प्रपञ्चे युद्धाः न जायन्ते. हिंसमार्गाः धर्ममार्गश्च न वर्धते. एवं गीताभाष्य प्रोक्तया भक्तिदार रामानुजाचार्यः सर्वेषां दाहर्तिं प्रशंसम् अकरोत्. एतत् पुनरेकवारम् अहं धन्यवादान् समर्पयामि. एतद् अवकाशं दत्तवतेभ्यः इस्कान् सर्वेषां कृते संस्कृतविश्वविद्यालयस्यापि नमस्कारं कृत्वा विरमामि. धन्योऽस्मि.